ऐं ह्रीं श्रीं क्षं अनन्ताय नमः ॐ ऐं ह्रीं श्रीं अनन्ताय नमः ॐ विष्णुकराय नमः ॐ असनेदेवस्वरूपप्राणिनादेवं व्यक्तशिवसुचितमुद्यं प्राणान् ॐ ऐं ह्रीं श्रीं निवृत्त्यै नमः ॐ ऐं ह्रीं श्रीं प्रतिष्ठाय नमः ॐ ऐं ह्रीं श्रीं विद्याय नमः ॐ ऐं ह्रीं श्रीं ईं शान्त्यै नमः ॐ ऐं ह्रीं श्रीं धिकाय नमः ॐ ऐं ह्रीं श्रीं दीपिकाय नमः ॐ ऐं ह्रीं श्रीं रूं रेशिकाय नमः ॐ ऐं ह्रीं श्रीं रूं मोषिकाय नमः ॐ ऐं ह्रीं श्रीं रूं पराय नमः ॐ ऐं ह्रीं श्रीं रूं सूक्ष्माय नमः ॐ ऐं ह्रीं श्रीं सूक्ष्मामृताय नमः ॐ ऐं ह्रीं श्रीं ज्ञानाय नमः ॐ ऐं ह्रीं श्रीं ज्ञानामृताय नमः ॐ ऐं ह्रीं श्रीं आप्यायन्ये नमः ॐ ऐं ह्रीं श्रीं व्यापिन्ये नमः ॐ ऐं ह्रीं श्रीं व्योमरूपाय नमः इच्छाशक्ति नमः ॐ ऐं ह्रीं श्रीं ज्ञानशक्ति नमः ॐ ऐं ह्रीं श्रीं क्रियाशक्ति नमः ॐ ऐं ह्रीं श्रीं शक्त्यात्मने नमः ॐ अमृतं वै प्राणाय सर्वक्रियते ॐ ऐं ह्रीं श्रीं चिदात्मने नमः ॐ ऐं ह्रीं श्रीमानन्दात्मने नमः ॐ ऐं ह्रीं श्रीं शान्तात्मने नमः ॐ अमृतं वै प्राणाय सर्वक्रियते सुस्थिरो भव सुप्रसन्नो भव ॐ ऐं ह्रीं श्रीं ऊर्धाम्बोधिने नमः ॐ ऐं ह्रीं श्रीं रत्नदीपाय नमः ॐ ऐं ह्रीं श्रीं भवद्याय नमः ॐ ऐं ह्रीं श्रीं सन्तानवाटिकाय नमः ॐ ऐं ह्रीं श्रीं हरिचन्द्रवाटिकाय नमः ॐ ऐं ह्रीं श्रीं मन्दारवाटिकाय नमः ॐ ऐं ह्रीं श्रीं पारिजातवाटिकाय नमः ॐ ऐं ह्रीं श्रीं कदम्बवाटिकाय नमः ॐ ऐं ह्रीं श्रीं बिल्ववाटिकाय नमः ॐ ऐं ह्रीं श्रीं पुष्परागाय नमः ॐ ऐं ह्रीं श्रीं पद्मरागाय नमः ॐ ऐं ह्रीं श्रीं गोपेदात्मप्राकाराय नमः ॐ ऐं ह्रीं श्रीं वैडूर्यात्मप्राकाराय नमः ॐ ऐं ह्रीं श्रीं त्रिणीरत्नप्राकाराय नमः ॐ ऐं ह्रीं श्रीं मुक्तफलरत्नप्राकाराय नमः ॐ ऐं ह्रीं श्रीं मकररत्नप्राकाराय नमः ॐ ऐं ह्रीं श्रीं विद्रुवरत्नप्राकाराय नमः ॐ ऐं ह्रीं श्रीं माणिक्यमण्डपाय नमः ॐ ऐं ह्रीं श्रीं सहस्रतत्वमण्डपाय नमः ॐ ऐं ह्रीं श्रीं अमृतवाटिकाय नमः ॐ ऐं ह्रीं श्रीं अनन्तवाटिकाय नमः ॐ ऐं ह्रीं श्रीं विमर्शवाटिकाय नमः ॐ ऐं ह्रीं श्रीं बालाक्षाय नमः ॐ ऐं ह्रीं श्रीं चन्द्रिकाक्षकाय नमः ॐ ऐं ह्रीं श्रीं महाशृङ्गारमध्याम्बरिकाय नमः ॐ ऐं ह्रीं श्रीं महाउत्तानवीर्य नमः ॐ ऐं ह्रीं श्रीं चिन्तामृगराजाय नमः ॐ ऐं ह्रीं श्रीं पूर्वाम्नाय पूर्वोद्धाराय नमः ॐ ऐं ह्रीं श्रीं दक्षिणाम्नाय दक्षिणोद्धाराय नमः ॐ ऐं ह्रीं श्रीं पश्चिमाम्नाय पश्चिमोद्धाराय नमः ॐ ऐं ह्रीं श्रीं उत्तराम्नाय उत्तरोद्धाराय नमः ॐ ऐं ह्रीं श्रीं महामणिवेदिकाय नमः ॐ ऐं ह्रीं श्रीं महाप्रदीपवलयाय नमः ॐ ऐं ह्रीं श्रीं महासिंहासनाय नमः ॐ ऐं ह्रीं श्रीं ब्रह्ममय पंचपादकाय नमः ॐ ऐं ह्रीं श्रीं ईश्वरमय पंचपादकाय नमः ॐ ऐं ह्रीं श्रीं सदाशिवमय पंचमहामनकाय नमः ॐ ऐं ह्रीं श्रीं सतुलिकाय नमः ॐ ऐं ह्रीं श्रीं महानताय नमः ॐ ऐं ह्रीं श्रीं उन्मत्ते नमः ॐ ऐं ह्रीं श्रीं वृष्टे नमः ॐ ऐं ह्रीं श्रीं पुष्टे नमः ॐ ऐं ह्रीं श्रीं कीर्ते नमः ॐ ऐं ह्रीं श्रीं पुष्टे नमः ॐ ऐं ह्रीं श्रीं उत्कृष्टे नमः ॐ ऐं ह्रीं श्रीं बुद्धये नमः पंचप्रेतवने सदाशिवमग्ने अनेक शुद्धशक्तिमुदाय नमः राजराजेश्वर्यै नमो नमः असुरे देवस्वामिक्षोभ्रप्राणिगणो देवं योगपश्यवसुन्दरजमयान्तुते अमृतं वै प्राणानानिर्धास्तान्वक्वेदे स्थिरो भवानो भवात्मको भव सुप्रसन्नो भव स्थिरासनं कुरु आवाहयामि विस्तावय सर्वेभ्यो देवताभ्यो नमः अक्षितलेन आवाहयामि सुवर्णरत्नखड्गसिंहान् समर्पयामि पादयोपाद्यं समर्पयामि हस्ते दर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नपयामि ॐ जातवेदसे सुनवामसोमरादि यतोनिदः निवेदः स्तनः परदुर्गाविश्वानावेदसंसृतातिथ्यः कामग्निवर्णान्तुधाचरन्ते वैरोजनीं कर्मपरिष्टाः दुर्गां देवीं शरणमहं प्रपद्ये स्तनसुरसे नमः अग्ने संवारयानुस्मान् दुर्गा ओष्ठुदेवे बहुदानवरवे भवालोकायत्याशियोः विश्वानिनो दुर्गः जातवे तस्मिन्नन्ननावादृशाचवर्षे अग्ने दिवङ्गनसागुणानोऽस्माकं बोध्यपितादनोनाः रुदराजितकुम्भमान उग्रमग्निकं भवेर्मरमासुरस्तात्
तनःपर्युगानुष्काक्षां देवो विवृताति गृहे तस्योषिकमेभ्यो त्वरेणाश्रवतानुविसर्जे पाञ्चालाग्ने धर्मं विप्रयत्नात्मभेदो भगवायस्ता गोभैष्णवैरभिचन्द्रे यष्टोरुष्करेम नागस्य वृष्टवन् सम्पदा नवैष्णवीलोकेहमादिन्दा कात्यायनाय विद्महे विद्यवमादिने तन्नो दुर्गे प्रचोदयात् हिरण्यवर्णां वर्णेन सुवर्णस्वजा चन्द्रां विद्महे लक्ष्मीं जातवेदो ममावः तामावः जातवेदो लक्ष्मीं सर्वकामिनीं यस्यां हिरण्यं विद्ये अङ्गावष्टुम्भुजाः अश्वपूर्वां प्रबोधिनी श्रियदेवी वक्वे सेर्मा देवेभ्यां कान्तोऽस्लां हिरण्यस्त्राकारामात्रां जगत्ते दृष्टां सर्वैर्ने अस्मेष्टां वतोर्णां सां विभोपक्रियस्यं चन्द्रां प्रभासां विदुराश्वत्ते लोके देवदृष्टां तारां तां वज्रीं शरणं प्रपद्ये लक्ष्मीं मे नश्चितां तां वृणे आदित्यवर्णेन वसोजातो रसपरितो वृक्षोद्भिः तस्य फलान्तपसोर्मुक्तमायान्तरायाश्च वाक्या लक्ष्मीः उपैष्णवान्ते प्रकीर्ति शमनाथान् भूतोऽस्त्रास्ते शृङ्गेतिवत्यन्तदातुमे क्षुत्रिवासां प्राञ्जेष्टां लक्ष्मीं दासयाम्यहम् अभोजनसमर्थ्यञ्च सर्वान् मे गृहान् सन्दर्पाणान्तरादृशां नित्यपुष्टां करीजीः ईश्वरी कुन्धर्वभूतानां श्रीर्मे भजला अलक्ष्मीर्मे दृष्टा मनदक्का कोटिम्बाच सत्यमशीमहे पशूनां कंठमेन प्रजाभूता भैरवभगत्तमान् श्रियं पासे मे गृहे मातरं पत्तमार्णे आवपदलिज्ञानैकेतोदयविदेः इषदेवीं मातरं श्रियं पासे मे गृहे आर्द्रां पुष्करणीं मुष्टिवर्णां मे माने सूर्यां विद्महे लक्ष्मीं जातवेदो भावः आर्द्रां विष्करणीं मिङ्गलावत्तमाने चन्द्रां विद्महे लक्ष्मीं जातवेदो भावः तामावः जातवेदो लक्ष्मीं सर्वकामिनीः यस्यां हिरण्यमित्ते अङ्गामशुम्भषाः अश्विरवेदो भूत्वादिव्यादादिमन्वः धियपरियदेवासर्वजये आनन्दकटलं जीवादिक्लेशस्तां जयते पुत्रां देवता तस्मादेवतो प्रवत्ताक्षेत्रसुरे ब्रह्माणां भैरवताक्षेत्रसौख्यसभाभ्याम् अश्वराजगोदाय नन्दाय महाबले धनं मेधुरां देवे सर्वकामां सिद्धये पुत्रपौत्रवृद्धान्यमतिष्वलभोज भुजानां भवतिमाताश्वरभवता चन्द्राभां लक्ष्मीमीशानां सूर्याभां देवेश्वरी चन्द्रसूर्याखिलर्वाभान्ते महाकर्मापायिने महाभक्तिधरं वायुधरं सूर्यो धर्मतः धनमिन्द्रो बृहस्पतिर्वर्णं धर्मकुले वैरते यथोमुखमथोमुखमथोन्द्रानस्तो वन्दनस्तु सौम्यामश्युन्द्रां सौम्यां नक्रोदोषवान् यदेन्द्रमो नासुरान्ते भवतु ज्ञानां भक्तानां श्रेष्ठोऽङ्गजवेन्द्रा परिशुद्धे विमानोवासस्य विद्युतः ग्रहं सर्ववीर्यान्यव ब्रह्मत्रियोजहे अस्मप्रिये वसीवतं देवकुमारे उपदाय दाक्षी विश्वप्रिये विष्णुमनोमकोरेस्पादत्वं विसर्जस्वां यासा पुत्तां विपुलघटदेवत्वत्राय दाक्षी गम्भीरावर्तना विजनवर्णवदायोगोत्तरीयान् लक्ष्मी दिव्ये विजयविजय मणिकरकण्डे सुराग्रामकुपै नित्यस्तावतावसुद्वेदप्रभाङ्गचित्तां लक्ष्मीं क्षीरपुत्रावण्यां श्रीरङ्गदानेश्वरी दासीभूतवसुदेवतां लौकैकदीपाङ्करां श्रीमन्मङ्गलाक्षरब्रह्मेन्द्रङ्गाधरां तां त्रैलोक्यमुक्तिं नरजां वन्दे भगवत्प्रियां शुद्धलक्ष्मी मोक्षलक्ष्मी लक्ष्मी सरस्वती श्रीलक्ष्मी शाश्वतमसर्वदां रां पिडोपाशवी सुत्राङ्गे वन्दे गौरावृत्तां बालार्ककोटिप्रतिभान्ते प्रामेयवत्वां जगदीश्वरीत्रां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते अस्तुभिवस्त्राणां चन्द्रमयि राहुलरामावक्त्रां अत्राप्तयाः शिक्षाज्ञाने वैदेशानां लक्ष्मीर्देवतानपाचे गौरीदेवी सरस्वदेवाय भगवाजिनीवदे वीणावदेवतो गौरीमन्मनानिर्देवदेवदेवानसुदे अष्टावदेनोदे कोटि सहस्राग्रावरमेव्यावन्नामादीति विद्मविश्वतीश्वरीमे अन्नो लक्ष्मी प्रचोदयात् श्री
महालक्ष्मी महागौरी महाकाली महालक्ष्मी महादुर्गी महासरस्वती राजराजेश्वरी जगदम्बा स्वरूपिणी देवताभ्यो नमः नानाविधाः समर्पयामि वस्त्रयुक्तं समर्पयामि अभिवस्त्राधनान्नर्षावधेनासुतकाः पूजमानः अभिरुद्राभक्तवेदधृण्यानुसारः देवसोमः वस्त्रयुक्तं समर्पयामि यज्ञोपवीतं परं पवित्रं यावदेव्यं स्वयं प्रसादः आयुष्यमध्यं प्रतिपत्य विप्रविज्ञो वेदं परमस्तु तेजः यज्ञोपवीतास्य अक्षरान् समर्पयामि गन्धद्वारान्तरादृशां ईश्वरी सर्वभूतानान्तारूपमेयं श्रीगन्धान्तारयामि आयदेवे वरायदे दूर्वारो कृष्णे सदाशिवन्दने काले रुद्रस्य ग्रहायिवे गन्धस्योपरि अलङ्करणास्य अक्षरान् समर्पयामि सुगन्धचन्दनरुद्रव्यानि पूजयामि पुष्पैः पूजयामि पूर्वस्तुते ॐ दुर्गाय नमः पादौ पूजयामि ॐ तेजाय नमः भृगौ पूजयामि ॐ वर्णाय नमः जातिं पूजयामि ॐ हरिप्रियाय नमः हृं पूजयामि ॐ पार्वत्यै नमः गणं पूजयामि ॐ आर्याय नमः नाभिं पूजयामि ॐ जगन्नाथाय नमः हृं पूजयामि ॐ मङ्गलाय नमः वृक्षं पूजयामि ॐ शिवाय नमः उदयं पूजयामि ॐ माहेश्वरी नमः कण्ठं पूजयामि ॐ विष्णुवद्याय नमः स्कन्धं पूजयामि ॐ काल्याय नमः बाहुं पूजयामि अद्याय नमः हस्तं पूजयामि वरदाय नमः वरं पूजयामि शुभादित्ये नमः नासिकं पूजयामि ॐ कमलाक्षे नमः नेत्रं पूजयामि अम्बिकाय नमः शिरः पूजयामि ॐ देव्ये नमः सर्वाङ्गानि पूजयामि सर्वाङ्गानि पूजयामि చెప్తున్నా ओम ऐं श्रीं रजताचलशृङ्गारमध्यस्थाय नमो नमः। ओम ऐं श्रीं हिमाचलमहांशभावनाय नमो नमः। ओम ऐं श्रीं शङ्करार्थाङ्गसौन्दर्यशरीराय नमो नमः। ओम ऐं श्रीं नरस्थलगतस्वच्छविग्रहाय नमो नमः। ओम ऐं श्रीं महातिशयसौन्दर्यलावण्याय नमो नमः। ओम ऐं श्रीं शशाङ्कशेखरप्राणवल्लभाय नमो नमः।
ओम ऐं ह्रीं श्रीं सदा पंचसात्विक स्वरूपाय नमो नमः ओम ऐं ह्रीं श्रीं मध्यमाणिक्य कटक किरीटाय नमो नमः ओम ऐं ह्रीं श्रीं कस्तूरी तिलकोल्लासितलाय नमो नमः ओम ऐं ह्रीं श्रीं संसक्तकाय नमो नमः ओम ऐं ह्रीं श्रीं यशाम्बोरुहदलोचनाय नमो नमः ओम ऐं ह्रीं श्रीं जलश्चाम्बे पुष्पफलासिकाय नमो नमः ओम ऐं ह्रीं श्रीं सत्कञ्चताटङ्कयुगलाय नमो नमः ओम ऐं ह्रीं श्रीं मणिदर्पणसङ्काशकपोलाय नमो नमः ओम ऐं ह्रीं श्रीं ताम्बूलपूर्णस्फेरवदनाय नमो नमः ओम ऐं ह्रीं श्रीं शुभप्रदावीर्यजलधराय नमो नमः ओम ऐं ह्रीं श्रीं कम्बभोगसमुच्चेकन्दराय नमो नमः ओम ऐं ह्रीं श्रीं शूलमुक्ताफलोदरसुहारयाय नमो नमः ओम ऐं ह्रीं श्रीं शूलमुक्ताफलोदरसुहारयाय नमो नमः ओम ऐं ह्रीं श्रीं गिरीशबद्धमाङ्गल्यमङ्गलाय नमो नमः ओम ऐं ह्रीं श्रीं भक्तपाशाङ्कस्कञ्जराय नमो नमः ओम ऐं ह्रीं श्रीं भक्तभैरवमन्दारसुमालिन्ये नमो नमः ओम ऐं ह्रीं श्रीं वर्णकुम्भयुक्तवसुकुशाय नमो नमः ओम ऐं ह्रीं श्रीं मणियचतुर्बाहुसंयुक्ताय नमो नमः ओम ऐं ह्रीं श्रीं कनकाङ्गदकेयूरभूषिताय नमो नमः ओम ऐं ह्रीं श्रीं बृहत्सवर्णसौन्दर्यवसनाय नमो नमः ओम ऐं ह्रीं श्रीं हिरण्यतम्बुविलसज्जकराय नमो नमः ओम ऐं ह्रीं श्रीं भूषणसन्दोहरञ्जिताय नमो नमः ओम ऐं ह्रीं श्रीं पद्मरागसङ्काशचरणाय नमो नमः ओम ऐं ह्रीं श्रीं कामकोटिमहापुत्रवेदस्थाय नमो नमः ओम ऐं ह्रीं श्रीं कण्ठनेत्रकुलचन्द्रिकाय नमो नमः ओम ऐं ह्रीं श्रीं रमावाणिदीजिताय नमो नमः ओम ऐं ह्रीं श्रीं भक्तरक्षदाक्षिण्यकटाक्षाय नमो नमः ओम ऐं ह्रीं श्रीं ज्योतिर्गणोद्भुतोलकाङ्गे नमः ओम ऐं ह्रीं श्रीं नकापाङ्गवीक्षणाय नमो नमः ओम ऐं ह्रीं श्रीं भूमेन्द्रशिरोरत्नरञ्जिताय नमो नमः ओम ऐं ह्रीं श्रीं मुख्यपर्वतसेविताय नमो नमः ओम ऐं ह्रीं श्रीं लीलाकल्पितब्रह्माण्डमण्डलाय नमो नमः ओम ऐं ह्रीं श्रीं अमृतादिमहाशक्तिसंवृताय नमो नमः ओम ऐं ह्रीं श्रीं एकान्तवत्तसाम्राज्यदायिकाय नमो नमः ओम ऐं ह्रीं श्रीं समाराध्यपादुकाय नमो नमः ओम ऐं ह्रीं श्रीं विश्वमात्मवैभवाय नमो नमः ओम ऐं ह्रीं श्रीं भवदोर्वासपूरिताय नमो नमः ओम ऐं ह्रीं श्रीं भक्तसिद्धवत्सलाय नमो नमः ओम ऐं ह्रीं श्रीं महायन्त्रमध्यवर्तिन्ये नमो नमः ओम ऐं ह्रीं श्रीं कुण्डसम्भूतसुदेहाय नमो नमः ओम ऐं ह्रीं श्रीं मन्दारसन्दोहवन्दिताय नमो नमः ओम ऐं ह्रीं श्रीं गजनान्दवरदाय नमो नमः ओम ऐं ह्रीं श्रीं विष्णुवरदाय नमो नमः ओम ऐं ह्रीं श्रीं करुणापुरपूरिताय नमो नमः ओम ऐं ह्रीं सच्चिदानन्दसंयुक्ताय नमो नमः ओम ऐं ह्रीं श्रीं संयुक्तप्रकाशाय नमो नमः ओम ऐं ह्रीं श्रीं विग्रहमध्यस्थाय नमो नमः ओम ऐं ह्रीं श्रीं महानिवृत्तिगुणादिक्यरहिताय नमो नमः ओम ऐं ह्रीं महामन्दाकलिपद्यनिवासाय नमो नमः ओम ऐं ह्रीं श्रीं सप्तशक्तिरामसाक्षिभूताय नमो नमः ओम ऐं ह्रीं श्रीं महापापपापानां विनाशिन्ये नमो नमः ओम ऐं ह्रीं श्रीं महावीर्यवन्यनाय नमो नमः ओम ऐं ह्रीं समस्तदेवदन्वप्रेरकाय नमो नमः ओम ऐं ह्रीं श्रीं समस्तहृदयाम्बोजिनिलयाय नमो नमः ओम ऐं ह्रीं श्रीं अनाहतमहाभक्तमन्दिराय नमो नमः ओम ऐं ह्रीं सहस्रारसरोजातवासिताय नमो नमः ओम ऐं ह्रीं श्रीं भक्ताय नमो नमः ओम ऐं वाणी गायत्री सावित्री सन्नताय नमो नमः ओम ऐं ह्रीं रमा भूमिसुताराध्यपदाब्जाय नमो नमः ओम ऐं ह्रीं लोपामुद्राक्षसेवच्छरणाय नमो नमः ओम ऐं ह्रीं सहस्रसौन्दर्यशरीराय नमो नमः ओम ऐं ह्रीं श्रीं भावनामाधुन्दुष्टोदयाय नमो नमः ओम ऐं ह्रीं श्रीं सम्पूर्णविज्ञानसिद्धिदाय नमो नमः ओम ऐं ह्रीं श्रीं रोचनकुतोल्लासफलदाय नमो नमः ओम ऐं ह्रीं श्रीं मणिद्वीपमध्यगाय नमो नमः ओम ऐं ह्रीं श्रीं नमो नमः ओम ऐं ह्रीं श्रीं नाथसोदरीभूतशोभिताय नमो नमः ओम ऐं ह्रीं श्रीं शेखरभक्तादिवञ्जनाय नमो नमः ओम ऐं ह्रीं श्रीं नमो नमः ओम ऐं ह्रीं नारायणाभीष्टवरदाय नमो नमः ओम ऐं ह्रीं श्रीं तिरोधनसङ्कल्पाय नमो नमः ओम ऐं ह्रीं श्रीं दोषाक्षिमन्त्रोद्यगाय नमो नमः ओम ऐं ह्रीं श्रीं भजम्भूतदिव्यमूर्ते नमो नमः ओम ऐं ह्रीं श्रीं मुख्यवियोगाय नमो नमः ओम ऐं ह्रीं श्रीं नमो नमः ओम ऐं ह्रीं मण्डलैत्यमहाभक्तनाशनाय नमो नमः ओम ऐं ह्रीं दूरबण्डशिरश्चेतनिपुराय नमो नमः ओम ऐं ह्रीं श्रीं यात्राच्युतसुरादिसुराय नमो नमः ओम ऐं ह्रीं श्रीं मुण्डशुम्भकण्डनाय नमो नमः ओम ऐं ह्रीं अक्षराक्षरक्तलिप्पाशिक्षणाय नमो नमः ओम ऐं ह्रीं महिषासुरगोर्विदनिग्रहाय नमो नमः ओम ऐं ह्रीं श्रीं केशवोत्सवकारणाय नमो नमः ओम ऐं ह्रीं महेशविक्रमोत्सव
भगवाय नमो नमः ओम नीलमणिकाम्बोजनाय नमो नमः विज्ञान भावनाय नमो नमः जलालोकवञ्जनाय नमो नमः विज्ञान सिद्धिदाय नमो नमः क्रोधशक्तिनाशनाय नमो नमः राजात्मसरोजाय नमो नमः भक्त विज्ञान निधानाय नमो नमः सूदनाय नमो नमः दक्षिणामूर्ति मनोज्ञाय नमो नमः वेदांत संपूज्य महिमने नमः ओम दक्षिणामूर्तिवेशाढ्याय नमो नमः मानेक्षु गोदन्न पंडिताय नमो नमः श्रीरमणमांगल्य मंगलाय नमो नमः महादेव समायुक्त शरीराय नमो नमः महादेव लोकसुख महादेवी नमो नमः ओम श्री ललितांबिकाय नमो नमः देवताभ्यो नमः नानाविधपरिमलपत्र पुष्पाक्षरान् समर्पयामि धूपमाग्रापयामि वनस्पत्यर्भवैर्गन्धैः प्रसञ्जतः आग्रे सर्वदेवानां धूपो दूरदूरदूरन्दोर्वयं महाकाली महालक्ष्मी महादुर्गे महावस्ते राजराजेश्वरी जगदम्बा स्वरूपिणी देवताभ्यो नमः प्रत्यक्ष दीपं दर्शयामि धूपदीपानन्तरं आचमनीयान् समर्पयामि निवेदनान् समर्पयामि व्यापनेर्यापनाविष्पायाश्च विष्णुनेः बृहस्पति प्रसूदास्तानमञ्जन्वमसा ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् तदन्त्वा सत्येन परिषिञ्चयामि अमृतोऽस्तु अमृतोऽस्पृशे स्वाहा ओम प्राणाय स्वाहा ओम पानाय स्वाहा ओम ज्ञानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा महाकाली महालक्ष्मी महादुर्गे महानमस्ते राजराजेश्वरी जगदम्बा स्वरूपिणी देवताभ्यो नारीकेण कदलीफला बहुबीजफलान् निवेदयामि ओम ब्रह्मणे स्वाहा उत्तराभरणं समर्पयामि हस्तो प्रक्षालयामि पादौ प्रक्षालयामि मुखे आचमनीयं समर्पयामि भोगे कर्पूरेणागवल्लीतरेत मुक्ताचरणसमयुक्तं ताम्बूलं प्रतिपुष्करा हिरण्यगर्भगर्भस्थमेव वैजं विभावसोः अनन्तमुनिवैश्यानविप्रयश्चमे ताम्बूलाति दक्षिणाति अक्षतान् समर्पयामि अथ मङ्गलनीराजनानन्ददीपं दर्शयामि ओम हिरण्यपात्रं पूर्णं ददाति तदव्यो दानेति एकदा ब्रह्मणोपहरति एकदा द्विजमानायुक्तेजोद्धाति आवहं दीरन्वाना कुर्वानादरमात्मनः वासाकुदृण्डवानेषु तरुपदा ततो मे श्रियमावः अग्निर्नः पादवृत्तिकाः नक्षत्रं देवमिन्द्रिया
इदमासां विचक्षण अविरासञ्जुहोतर यस्य भान्तिरस्मयो यस्य केतवः यस्तेमा विश्वाभुवनानि सर्वाः सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवस्तु विचेतसासो आनन्दगर्भूरिक्तदिव्यमङ्गलनीराजनानन्ददीपं दर्शयामि जलाध्यक्षापयामि नमस्करोमि ॐ धाता प्रस्तावजहार चक्रप्रवित्तामृतः त्वमेवं विद्वानमृते भवति नान्यः पन्थाय नायुज्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भो विश्वं नारायणं देवक्षरं परं वद विश्वतः परमान् नित्यं विश्वं नारायणं वद विश्वमेवेदं वदस्तद्विश्वपरियते पदविश्वस्यास्मेश्वरं भगवतिलं नारायणं महाज्ञेयं विश्वात्मानं परायण नारायणो ज्योतिरात्मा नारायणपरः नारायणब्रह्मतत्त्वं नारायणपरः नारायणो ध्यानाध्यानं नारायणपरः यश्च इत्यचेतनं विश्वमे एत्यदेव अन्तर्बहिश्च सर्वं व्याप्य नारायणः अनन्तं कविकुलसमुदयन्तं विश्वशम्भः पद्मकोशपदे काशिकं हरेश्चाप्यदामकान् अथवादिश्चाविदश्चाण्डेनाभ्यामुपतिष्ठते ज्वालमालाकरं भावे विश्वस्यायतनं महत पन्तलकं जलादुस्थिरं तस्याघोषणं दिव तस्यां ते दुर्गतोषं सर्वं दलित तस्य मध्ये महानिर्विश्वाचर्विश्वमुखः शोकगोगिमेवं निष्ठन्नाहारविरक्तये गिरेवोधवदश्चायस्तैस्तत्सुतः सन्तावैतस्येवामानरोस्तः तस्य मध्ये विजगार्योद्धारगोस्तुलः नेरदायवञ्जलिताविद्युल्लेखेवभास्वरः देवारजोगवतन्वे वेदादास्तुरमः तस्यार्तिकाया मध्ये परमात्मागोस्तुलः तत्प्रथमसुतरस्वरनिश्चयन्दस्तोक्षमप्रभुस्तुलः ॐ ब्रह्मा ॐ दायो ॐ दात्मा ॐ सत्य ॐ परमः अन्तश्चरतो तेजोग्रहायां विष्णुमूर्तिभ्यं तं वेद्यं वैषत्कारस्तं विष्णुस्तं ब्रह्मात्मं गयामि मङ्गलाभावो ज्योतिर्संसर्गमतोऽस्तरो राजाधिराजाय प्रसह्यसायिने नमो वेद्महे ईश्वराय कर्महे तमे कामाय वैश्यान् कामेश्वरो ईश्वरोत्साह कुबेराय वैश्वराय महाराजाय नमः अधैतं विश्वैतन्निर्वये यज्ञो वै विष्णुः यज्ञेकामसर्वसुते ज्योतिर्ज्योति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठाय स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् महादेव्यै विद्महे विष्णुपत्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् मत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो विष्णुः प्रचोदयात् कात्यायनाय विद्महे विष्णुभवाय धीमहि तन्नो दुर्गे प्रचोदयात् वेदात्मनाय विद्महे विष्णुगर्भाय धीमहि तन्नो प्रचोदयात् ब्रह्मवत्यै विद्महे वीणावाणीय धीमहि तन्नो वाणी प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् भास्कराय विद्महे महत्शिखराय धीमहि तन्नो आदित्य प्रचोदयात् तत्पुरुषाय विद्महे श्रीसुतग्रस्ताय धीमहि तन्नो नरसिंह प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो शम्भुक प्रचोदयात् कालकालाय विद्महे महाकालाय धीमहि तन्नो कालभैरव प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णवक्षाय धीमहि तन्नो गरुडः प्रचोदयात् ईशानस्तुत्यारामेश्वरस्वपुंसारा ब्रह्मादिब्रह्मा शिवोमे महागणपति महागणपति महादेवी महासरस्वती राजराजेश्वरी जगदम्बा पूर्वगणे देवताभ्यो नमः शतचण्डीदेवताभ्यो नमः नानाविध सुवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि प्रदक्षिणा यानि कान्यपापानि निर्मानुकाञ्च कानिचनक्षमेवते पापोऽहं पापविमहं पापात्मा पापस्वः राहिमानुप्रिया देवा शरणागता अन्यथा नास्ति त्वमेव मम परमेश्वरी त्वं मया कोण्डी त्वया देवा परिपूर्णं भगवान् सर्वात्मनोऽन्ते
प्रथमदिवसपूजनेन भगवान् सर्वात्मन भगवन्ते महाकाली महालक्ष्मी महादुर्गे महासरस्वती आत्मप्रदक्षिणमस्कारां समर्पयामि। श्रीमत्याज्ञामोक्षं पूजाख्यादिशो पूजादिक्षेमं पूजयामि। चित्रमाश्चादयामि आग्राभ्यामि चन्द्रशयामि स्वामयामि आन्दोलिकामावहयामि ज्ञानारोहयामि राजोपचार वस्योपचार यंत्रोपचार मंत्रोपचार तंत्रोपचार देवोपचार शास्त्रोपचार वेदोपचार वस्योपचार शिष्योपचार सर्वोपचार पूजां समर्पयामि। यस्त्वत्याजरामोक्कारो पूजाख्यादिशो मंत्रहीनं भक्तिहीनं परमेश्वरी यत्पूजं मया त्वया देवा परिपूर्णं भगवान् सर्वात्मका सर्वन्ते वेदस्तावाय सर्वेभ्यो देवता सुप्रीता सुप्रसन्ना वरदा भवतो बलो गजानन महाराज की जय बोलो जगदम्ब महाराज की जय सहस्रवरदा देवी सर्वराजदायुरा शतमानं भवति शताय पुरुषेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठते अपराधराजमानः कल्याणः अभिर्गेर्भिर्धर्मोनवाप्यादिवर्धमानः यथा स्तोत्रभ्यो वै गोत्रायायुष्टमायोदयस्याम ब्रह्म प्रावादिष्वतन्नो महासीस्वर्णिद्यन्त्यहं दिशं व्यादासो युक्तविद्वान् क्षमस्व परमेश्वरि सर्व अपराध क्षमाहम्। अध्याङ्कराभ्याङ्करणाभ्यां प्रणामोष्टाङ्गमुच्यते